today, so can think maybe you and we can start with your will, revise the Vibhakti Adhikara. ओके Ravichandran ji, maybe you yourself can do the first or read the विभक्त Vibhakti Adhikara. ओके विच इज अनाभिहिते टू आना टू वन थ्री. टू सॉरी वन सेकंड ओके, जस्ट अ सेकंड, आई अरे स्टार्ट द ट्रिप क्लास एंड देन वी कैन ओके. सो टुडे इज जस्ट अ सेकंड, जस्ट 35. नमस्सर्वेभ्यः. अद्य सिद्धान्तकौमुद्याः कारकप्रकरणे पञ्चत्रिंशः पाठः, अक्टोबर् मासस्य अष्टाविंशः दिनाङ्कः. एनाक्षरसमाम्नायमधिगम्य महेश्वरव्याकरणम् प्रोक्तम् तस्मै पाणिनये नमः. अम्बररुचिम् भाष्यकारम् पतञ्जलिम् पाणिनिम् सूत्रकारम् च प्रणतोऽस्मि मुनित्रयम्. मुनित्रयम् नमस्कृत्य रुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयम् विरच्यते. अष्टाध्याय्यां विभक्तिधिकारं पठामः. सो यस, रविचंदन जी. शुड आई स्टार्ट ओके या अनभिहिते कर्मणि द्वितीया आतृतीया च होश्चन्दसि अन्तरान्तरेण युक्ते कालाध्वरणो अध्वरणोरत्यन्त संयोगे अपवर्गे तृतीया सप्तमी पञ्चम्यो कारकमध्ये कर्म प्रवचनीय युक्ते द्वितीया यस्मादधिकं यस्य च ईश्वरवचनं तत्र सप्तमी पञ्चम्यापां परिभिः प्रतिनिधि प्रतिदाने च यस्मात् गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम् अनध्वनि चतुर्थी संप्रदाने क्रियार्थ क्रिया क्रियार्थोपदस्य च कर्मणि स्थानिनः तुमर्था च भाववचनात् नम स्वस्ति स्वाहा स्वदा अलं वषट् योगाच्च मन्यकर्मण्य नाधरे विभाषा प्राणिषु कर्तृकर्मणयो तृतीया सहयुक्ते ओके कर्तृकरणयो तृतीया सहयुक्ते प्रधाने येनाङ्गविकारः इत्थं भूतलक्षणे संयोऽन्तरस्यां कर्मणि हेतौ अकर्तृणौ पञ्चमी विभाषागुणे स्त्रियां षष्ठी हेतुप्रयोगे सर्वनाम्ना तृतीया अपादाने पञ्चमी दिक्शब्द अंचु उत्तर पद जाहि युक्ते षष्ट्यत सर्त प्रत्यये प्रत्ययेन एनपा द्वितीया पृथक् विना नानाभिस्तृतीया अन्यतरस्यां करणे स्थोकाल्प कृच् कतिपय कतिपयस्याप् सत्त्ववचनस्य दूरान्तिकै षष्ट्यन्यतरस्यां दूरान्तिकार्थैः षष्ट्यन्यतरस्यां दूरान्तिकार्थेभ्यः द्वितीया च सप्तम्यधिकरणे च यस्य च भावेन भावलक्षणं षष्ठी चानाधरे स्वामी ईश्वरादि पदि दायाद साक्षि प्रतिभूत प्रसूतैश्च आयुक्त कुशलाभ्याम च सेवायाम यतश्च निर्धारणम पंचमी विभक्ते साधु नुपुणाभ्याम आचर्याम सप्तम्य प्रते प्रसितोत्सुकाभ्याम तृतीय च नक्षत्रे च लुपि प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमं संबोधने च सामंत्रितं तं एकवचनं संबुद्धिः षष्ठी शेषे न्यो विदर्थस्य करणे अधिगर्थ दयेषां कर्मणि किय प्रत्यत्ने जुजार्तानां भाववचनात् अज्वरे आशिषि नाथः जासि निप्रहण नाटक्रात विषां हिंसायां व्यवहार प्रणो समर्थयोः दिवस्तदर्थस्य विभाषोपसर्गे द्वितीया ब्राह्मणे प्रेषु ब्रूहोर्पिशो देव संप्रदाने देवता संप्रदाने प्रेषु ब्रूहोर
हविषो देवता संप्रदाने चतुर्थ बहुलम छंदसी यजेश करने कृत्वर्थ प्रयोगे काले अधिकरणे अकर्त कर्मणो कृति उभय प्राप्तो कर्मणि तस्य च वर्तमाने अधिकरणे वाचिनश्च न लोके व्यवय निष्ठा खलार्थ तृणाम खलार्थ तृणाम अनेक अनेको अनेको ओ अकेनोहोर भविष्य भविष्यादाय भविष्याद अनेकोहो भविष्यत आदमर्णयोः अकेनोहो भविष्यत आदमर्णयोः अकृत्यानां कर्तरीव तुल्यार्थे अतुलो अतुलो पाभ्याम तृतीया अन्यतरस्याम चतुर्थी च आशिष्य युष्म आशिष्य आशिष्य आयुष्य मद्र भद्र कुशल सुखार्थ हितैः दिगुरेकवचनम् ओके दिगुरेकवचनम् दिगुरेकवचनम् ओके हेलो हाँ थैंक यू म्यूटेड मैं मैं जनरली स्टॉप विद द फर्स्ट सूत्र ऑफ द नेक्स्ट वन मैं डोंट स्टॉप विद द एंड अनम्यूटेड और इट्स जस्ट ट्रेडिशन थैंक्स सो इन द होप दैट द ध्याना विल गो ऑन म्यूटेड स्टॉप एट दैट पॉइंट सो Okay, so if you can share your, you can run the show and. I thought it's already shown, isn't it showing already? It is showing. Yeah, the slideshow. If you can. Oh, sorry. I don't have the control, so I can. Okay. No, that's okay. Give control. Yeah. Okay. Give control. Okay. षष्ठी विभक्ति प्रकरणे स्मः षष्ठी शेषे इत्यनेन शेषे अर्थात् एतावता यदुक्तं क्रियाकारकसम्बन्धः अर्थात् सर्वाणि कारकाणि प्रातिपदिकार्थश्च उक्तः तद्भिन्नः सम्बन्धः सम्बन्धसामान्यः स्वस्वामिभावादिसम्बन्धः जन्यजनकभावः इत्यादयः ये सम्बन्धाः तेषु वाच्येषु षष्ठी विभक्तिर्भवति इति षष्ठीशेषे इत्यनेन उच्यते ततः पुनः षष्ठ्याः पुनर्विधानम् अस्ति प्रतिपदविधानम् इति उच्यते अर्थात् विशिष्य विशिष्टोच्चारणेन पुनः शेषे षष्ठी विधीयते तत्र प्रयोजनं षष्ठीविधानं न यतोहि षष्ठीशेषे इत्यनेनैव सर्वत्र षष्ठी विभक्तिः सिद्ध्यति किन्तु समास निवारणं प्रतिपदविधाना षष्ठी न समस्यते इति वार्तिककारः यत्र विशिष्य पुनर्विधानमस्ति षष्ठ्याः तत्र समासो न भवति इति तदर्थं शेषे षष्ठी इति पुनः पुनः उच्यते योमिदर्थस्य करणे अधीगर्थदयेषां कर्मणि कृञः प्रतियत्ने रुजार्थानां भाववचनानां अज्वरेः आशिषिनाथः जासि निप्रहण नाटक्राथपिषां हिंसायां व्यवहृपणो समर्थयोः इत्येतैः सूत्रैः सो दीस् आर् द सेवेन् सूत्रस् वेर् देर् हेस् बीन् प्रतिपदविधान षष्ठ्याः प्रतिपदविधानं दृश्यते ज्ञाधातोः स्मरणार्थकानां दय ईशधातूनां प्रयोगे कर्मणः ज्ञाधातोः प्रयोगे करणस्य अज्ञानार्थकस्य अर्थात् ज्ञानार्थके यत्र न भवति प्रवृत्तिः इत्यर्थे यत्र प्रयोगः सर्पिषः जानीते इत्यत्र सर्पिषः ज्ञानम् इत्यर्थे इति षष्ठ्यां व्यस्तप्रत्यय एव भवति न तु समस्तः एवमेव अन्येषु सूत्रेषु पुनर्विधानमस्ति येन कारणेन समासो न भवति ततः दिवस्तदर्थस्य इति उक्तं पूर्वं व्यवहृपणोः समर्थयोः समार्थकयोः व्यवहृ व्यवहृ व्यवि अव उपसर्गपूर्वकस्य हृ धातोः तथा पणधातोः समानार्थकत्वं द्यूते अथवा क्रयविक्रयव्यवहारे सो इन् द सेन्स् आफ् गैम्ब्लिङ्ग् आर् इन् सेल् बयिङ्ग् एण्ड् सेल्लिङ्ग् वेन् दीस् टु धातोस् आर् यूस्ड् कर्मणः शेषे षष्ठी भवति इति उक्तं
दिवः तदर्थस्य सैव अर्थः यत्र दिव धातोः तत्रापि कर्मणः भवति किन्तु कर्मणः एव षष्ठी न तु शेषष्ठी व्याख्यानात् सो अकॉर्डिंग टू द व्याख्यान ही सेज दैट इट इज कर्मणि एव षष्ठी न तु शेषष्ठी दिस इज नॉट शेषष्ठी देयरफॉर इट डज नॉट अल्टर द समास ओके शेषष्ठी यदि पुनः विधीयते तर्हि एव समासस्य निषेधः अत्र कर्मणः एव षष्ठी विभक्तिः साक्षात् विधीयते दिवस तदर्थस्य शतस्य दीव्यति अर्थात् शतं दीव्यति ही गैम्बल्स 100 रुपीस और ही बाइस एंड सेल समथिंग विद द हेल्प ऑफ इट सो तस्मिन् अर्थे षष्ठी विभक्ति ही भवति कर्मणः एव सो इवन इफ इट इज शेष तदानीं शेषे षष्ठी इत्यनेन षष्ठी भवति यदि कर्म विवक्षते तदापि षष्ठी एव भवति सो देयर इज नो द्वितीय प्रयोग इफ दिवधातु इज यूज्ड इन द सेंस ऑफ गैम्बलिंग और इन बाइंग एंड सेलिंग अन्येषु अर्थेषु दिवधातुः नानार्थकः ब्राह्मणं दीव्यति इत्युक्ते स्तौति इत्येव अर्थः स्तुतिं करोति इत्यर्थः ततः विभाषा उपसर्गे यदि उपसर्गपूर्वकः दिवधातुः तर्हि विकल्पेन षष्ठी भवति तदभावे द्वितीया सो द्वितीयायाः अपि प्रयोगः भवति षष्ठ्याः अपि प्रयोगः भवति शतस्य शतं वा प्रतिदीव्यति अग्रिमं सूत्रमस्ति प्रेष्य ब्रुवोर् हविषो देवता संप्रदाने प्रेष्य ब्रुवोः हविषः देवता संप्रदाने इति त्रीणि पदानि षष्ठी शेषे इत्यतः षष्ठी इत्येन वर्तते अधिकर्थदयेषाम् इत्यतः कर्मणि इत्येन वर्तते देवता संप्रदानके अर्थे वर्तमानयोः प्रेष्य ब्रुवोः कर्मणः हविषः वाचकात् षष्ठी स्यात् इति सूत्रार्थः अत्रापि कर्मणः एव षष्ठी भवति कर्मणि विवक्षिते एव षष्ठी भवति सो तदा प्रेष्य ब्रुवोः प्रेष्य धातुः प्र इति उपसर्गपूर्वकः इष धातुः दैवादिकः तथा ब्रू ब्रूयि व्यक्तायां वाचि इति धातुः एतेषां प्रयोगे कर्मणः कर्मपदं यदस्ति हविर्वाचकं सो इफ इट इंडिकेट्स अ हविश समथिंग विच इज गिवन ऑफर्ड इन अ सैक्रिफाइस हविषः वाचकान् षष्ठी विभक्तिर् भवति प्रेष्य ब्रुवोः इति व्याख्याने इषगतौ दिवादिः इष्यन्नन्तः सो इष्य इति सविकरणः निर्दिश्यते उपसर्गवशात् प्रेरणे वर्तते सो हियर इट मीन्स प्रेषयति इष्यति इत्युक्ते गच्छति इत्यर्थः प्रेषयति इत्युक्ते टु सेंड अथवा प्रेषयति सो इषगतौ दिवादिष्यन्नन्तः उपसर्गवशात् प्रेरणे वर्तते प्रेष्यश्च ब्रूश्च तयोः इति विग्रहः कर्मणः इति अधीगर्थ इत्यतः कर्मणि इति अनुवृत्तं षष्ठ्या विपरिणम्यते इति भावः हविषः इति सो व्हाट इज हविस् हविष् शब्दः न स्वरूपपरः किन्तु हविर्विशेषवाचकशब्दपरः सो इट डज नॉट मीन व्हेन द वर्ड हविस् इज देयर हविषः इत्युक्ते हविष् शब्दः इति न हविर्विशेषवाचकः अ वर्ड विच इंडिकेट्स अ स्पेसिफिक टाइप ऑफ हविस् न स्वरूपपरः किन्तु हविर्विशेषवाचकशब्दपरः व्याख्यानात् तथा च देवतासंप्रदानकक्रियावाचिनोः प्रेष्यब्रुवोः सो वेन् दीस् टु वर्ब्स् आर् यूस्ड् इन् द सेन्स् आफ् गिविङ्ग् आर् सेण्डिङ्ग् संथिङ्ग् फार् द गाड्स् देवताभ्यः संप्रदीयते इति यत्र प्रयोगः प्रेष्यब्रुवोः कर्मीभूतः यः हविर्विशेषः तद्वाचकात् शब्दान् षष्ठी इति फलितम् अत्रापि शेषः इति न अनुवर्तते व्याख्यानात् तथा च द्वितीयापवादः अयम् इट इज एन एक्सेप्शन टू द्वितीया बिकॉज कर्म कर्मणि द्वितीया विभक्तिः अभविष्यत् तद्बाधित्वा अनेन षष्ठी विधीयते अग्नये छागस्य हविषो वपाया मेदसः प्रेष्य अनुब्रूहि वा तो प्रेष्य अथवा अनुब्रूहि इति धातोः प्रयोगः प्रेष्य धातोः ब्रू धातोश्च प्रयोगे हविः अस्ति हविर्विशेषः वपायाः मेधसः
Chagasya vapaya aham edasaha. The vapa and medas are the particular kinds of this. Medas is the fatty portion, and vapa, it is a thin film-like thing, and it's taken from the diaphragm of, that is a partition between the abdominal cavity and the lung respiratory cavity. So that is called vapa. So that is usually preferred for havis. So chagasya vapayaha medasaha havishaha preshya iti anvayaha. So if you look at the vyakhyana agneya chagasya iti maitravaranam prati adhvaryu kartukaha ayam sampraishaha. So it is comes in the context of samyajna, where the havis is for maitravaruna. हे मैत्रावरुण अग्न्युद्देश्येन प्रदास्यमानं छाग संबंधी यद्भविः वपाख्यं मेदोरूपं तत् प्रेष्य. सो ऑल ऑफ देम रिफर टू द सेम. वपा इज द नेम ऑफ दैट पर्टिकुलर पार्ट, एंड मेदस इज, इट इज फैटी इन कंटेंट. हविः वपाख्यं मेदोरूपं तत् प्रेष्य. होता यक्षदग्निं छागस्य वपाया मेदसो जुषतां हविर्होतिर्यज इति प्रैष्येण प्रकाशये इत्यर्थः. प्रकाशय इत्यर्थः. सो इट इज इन द कॉन्टेक्स्ट कंप्लीटली ऑफ यज्ञ. अत्र यद्यपि ओके, सो दिस पर्टिकुलर थिंग इज डायरेक्टली फ्रॉम वैदिक मंत्र. सो अत्र वपायाः मेदसः इति षष्ठी विभक्तिः अनेन सूत्रेण. सो दैट इज बिकॉज़ ऑफ द सूत्र प्रेष्य ब्रुवोर हविषो देवता संप्रदाने. सो ही सेज दैट द टेक्स्ट फाउंड इन करंट प्रातिशाख्यास इज स्लाइटली डिफरेंट, बट देयर आर सो मेनी शाखास, सो द वन व्हिच इज गिवन बाय भाष्यकार माइट हैव बीन इन सम अदर वन. सो अत्र यद्यपि अग्नये छागस्य वपाया मेदसः प्रेष्य इत्येव कल्पसूत्रेषु दृश्यते न तु हविषः इत्यपि. सो द वर्ड हविषः इज नॉट फाउंड इन करेंट कल्पसूत्रस्, तथापि तथा विधः प्रेषः भाष्योदाहरणात् क्वचिच्छाखायां ज्ञेयः. सो मेनी ऑफ द वेदशाखास हैव बीन लॉस्ट, सो मे बी इन वन थिंग दैट हविर, द वर्ड हविस वाज आल्सो देयर. सो द थिंग इज वेरी इंपॉर्टेंट बिकॉज वेद मंत्रस आर ऑलवेज कोटेड एज दे आर, देयर इज नो चेंज. यू डोंट ऐड अ वर्ड और डिलीट अ वर्ड फ्रॉम द वैदिक कॉन्टेक्स्ट. सो ही सेज द देयर इज अ स्लाइट डिफरेंस, इट माइट बी बिकॉज ऑफ द चेंज इन द शाखा. मेधशब्देन वस्त्रखण्डतुल्यः मांसविशेषः उच्यते. सो इट इज स्पेशल मांस विच इज रिसेम्बल्स अ पीस ऑफ क्लॉथ, इट इज लाइक अ फिल्म. सो दैट्स इट, अ वेरी लिमिटेड कॉन्टेक्स्ट ऑफ वैदिक द सैक्रिफाइसेस. कृत्वोर्थ प्रयोगे कालेधिकरणे इति अग्रिमं सूत्रं. कृत्वोर्थ प्रयोगे काले अधिकरणे, अधिकरणे षष्ठी भवति इत्यर्थः. षष्ठी इति अनुवर्तते, हाँ शेषे इत्यपि अनुवर्तते. कृत्वोर्थानां प्रयोगे कालवाचिनी अधिकरणे शेषे षष्ठी स्यात्. शेषे षष्ठी इति दिवस्तदर्थस्य इत्यादि पूर्वसूत्रे विच्छिन्नमपि शेषग्रहणं मण्डूकप्लुत्या इह अनुवर्तते व्याख्यानात्. So manduka pluti is one thing which Bhashyakara uses often, where you see that the anuvritti breaks off in between and then resumes. For example, in all the sutras we had this shesha coming from shashti shesha. If you look at the ashtadhyayi, all these are in a series starting from shashti shesha. So divas tadarthasya vibhashopasarge preshya bruvor havisho devata sampradane eshu sutra trishu sutreshu शेषे इत्यस्य अनुवृत्तिः नास्ति व्याख्यानात्. सो दट इज फ्रॉम द कमेंटरी वी डिसाइड दैट इट इज नॉट जस्ट शेषे षष्ठी, किंतु कर्मणि एव षष्ठी, यतो हि तत्र द्वितीयायाः प्रयोगः न दृश्यते. इफ यू से इट इज अ शेष षष्ठी, यू विल फाइंड षष्ठी एंड आल्सो कर्मणि विवक्षिते द्वितीया स्यात्. द्वितीयायाः प्रयोगः न दृश्यते इत्यतः कर्मणः एव षष्ठी विधानम् इति भाष्यकारैः व्याख्यातम्. अत्र तु पुनः मंडूक प्लुति, इट इज लाइक जंपिंग लाइक अ फ्रॉग. सो इट अनुवृत्ति स्किप्स अ कपल ऑफ सूत्रास इन बिटवीन एंड कम्स बैक. सो ही सेज इन दिस अगेन वी गेट बैक द शेषे षष्ठी. कृत्वोर्थानां प्रयोगे द एग्जांपल ही गिव्स इज पंचकृत्वः अन्नः भोजनम्. देयर आर थ्री सफिक्सेस, कृत्वसुच सुच एंड दैट इज वन मोर,
This is switch and yeah, I think this is. So these indicate repetition of kriya. Okay, so kriya samavihare, when there is repetition of kriya, you indicate this. You have this krita such and such pratyayas on sankhyavachakas, words which indicate number. Okay, for example, these are the ordinals. Basically, kritvorthas are the I think I'm always confused. I think it is the ordinal. You have the sorry, not the ordinal. That is the purana pratyaya. This is to indicate the number of times. For example, you have sakrit is once, and dvihi is twice. Ekam is one, and sakrit is once. So you have dve and dvihi, trihi, chatuhu, and from pancha you have panchakritvaha, shatkritvaha. It means five times. Five times you have something, you do something. So it is indicates the repetition of kriya. So panchakritvaha anhaha bhojanam. Panchakritvaha bhojanam. Five times. Having meals five times during the day. Anhaha. Adhikarana. Ahan is the adhikarana. Kalavachini adhikarane. Adhikarana which indicates time. Okay. So tasya adhikaranasya shashti vibhakti bhavati sheshe. Panchakritvaha anhaha bhojanam. पंचकृत्वः इति व्याख्याने पंचवारं वस्तुतः अधिकरणीभूतं यद् आहः तत्संबंधी भोजनम् इत्यर्थः. सो फाइव टाइम्स वस्तुतः अधिकरणीभूतं यद् आहः तत्संबंधी भोजनम्. सो मीन्स ड्यूरिंग द डे. So ahan is actually the day is the adhikarana tasya sheshe shashti bhavati sankhyayaha kriya abhyavritti ganane kritva suche. So that is the sutra kriya abhyavritti ganane. So when you are counting the number of times of repetition of kriya action, so then we have kritva suche iha shashtyaha sheshe punarvidhanat na samasaha. So yatra sheshe shashti punah vidhiyate pratipada vidhanam asti tatra samasaha nasti itteva प्रसंगः. पञ्चकृत्वः अन्हः भोजनम् द्विहि अन्हः भोजनम्. सो दिस इज द सुच् इन द सेम सेंस फॉर फ्रॉम पञ्च यू हैव द कृत्व सुच् फॉर द्वि त्रि चतुर यू हैव द सुच् प्रत्यय इंस्टेड ऑफ कृत्व सुच् वी डोंट हैव से द्विकृत्वः वी जस्ट से द्विहि द्विहि त्रिहि चतुः. So these are, it is the same meaning as kritva such. So dvihi anhaha bhojanam atra api tathaiva sheshe kim dvihi ahani adhyayanam. Sheshe shashti ityataha adhikarane vivakshite. When the adhikarana of ahan is actually intended to be conveyed, tada atu saptami vibhakti bhavatyeva. This is not an exception to, as he said, the previous case, since it is not sheshe shashti, it is an exception to dvitiya. Tata dvitiya vibhakti na bhavati shashtyeva bhavati ityartha. Atra tu sheshe arthat adhikarane avivakshite shashti bhavati. Chamatam adhikarane vivakshite saptami bhavati dvihi ahani adhyayanam. Ahani iti saptami api shruyata eva. Agrimam sutram asti kartrakarmanoh kriti. So a very important sutra. We generally say that shashti is not a karaka vibhakti, right? Because usually for it is not the main vibhakti which is mandated for a karaka, but shashti can still indicate karaka. It is not just sambandha. Esha eva karaka shashti iti uchyate. Basically shashti is of three kinds. There is upapada shashti, there is karaka shashti, two kinds. The one which we call it as the shesha shashti is the sambandha shashti, and this is the karaka shashti. Okay, so it directly depends on the karaka relation with the kriya, but the kriya as given by a kridanta. Sorry. शेषे किम् इति द्विहि अहनि अध्ययनम्. ही स्टडीज ट्वाइस ड्यूरिंग द डे. अहनि इत्यस्य अधिकरणे विवक्षिते अधिकरणत्वे विवक्षिते सप्तमी विभक्तिः भवति. सो सिंस इट सेज शेषे षष्ठी न तो अधिकरणस्य षष्ठी, इट डज नॉट से अधिकरणवाचकस्य षष्ठी भवति. तथा उक्ते षष्ठी विभक्तिरेव भवेत् सप्तमी न स्यात्. किन्तु इदानीम् अधिकरणे विवक्षिते
सप्तमी तस्य विवक्षायां संबंधमात्र विवक्षायां षष्ठी. So how do we know the difference? How do we know the difference whether it is seshe shakshi is coming here or whether it is kritvartha prayoga se shashti is coming here? Whether karaka shashti or seshe shashti, when I say kritvartha prayoga is not karaka shashti, it is still seshe shashti. Oh, still seshe shashti. Yes, the karaka shashti stands only here. Kartakarmanoh kriti. Or you can even say where the two sutras where it said divastadarthasya karmanaha shashti. Shashti, so that again, as he said, it is vyakhyanat. Only for those three sutras it has to be from the vyakhyana depending on the prayoga basically the bhasha. But the karaka shashti when we say, we refer always to kartakarmanoh kriti. Kriti. Okay. In the previous sutra, previous this thing, there was a word in Balamanorama, say prasthitam preshya. And he said prasthitam is an avyaktam. I just wanted to know what the meaning of the term was. If you, where is it? It is like when we are doing the chagasya, what is that? Yeah. Presha bruho havish saptam. Just before this. Anubruhitidaharanam. It is in page. Okay, Presha Bruho Hukim. Yeah, Agneya Chagasya Havirvapam Medo Juhudhi. Okay, so if you have a different Havisha Hakim, Agneya Gomayani Presha. Okay. So Devata Sampradanekim, Manakaya Purodasham Presha. Havishaha Prasthitatta Visheshane Sati. In the Balamanorama, there's one Pankti. We say, Indra Agnibhyam Chagasya Havirvapam Medaha Prasthitam Presha. And he said, prasthitam iti abjectam. Prasthitam prasha. No, he refers to the previous one. It says, havishaha prasthitatva visheshane prasthishedho vaktavyaha. Probably it's a vartika. I have to look at the bhashya. He says, if there is the havi, is the prasthita is given as a visheshana to havish. Hmm. And the word prasthita, then there is no shashti. That is why he says, vapam medaha havihi preshya. Right. Dvitiya vibhakti hi shruyate. So the dvitiya vibhakti is for because of the prasthita. Prasthita is given as a visheshana to havish. So prasthita means avyakta. I mean, why exactly they call the havish as avyakta? I have to look at the context. I cannot tell you. Because I looked at the dictionary meaning, it said given to, send to, which makes sense, but Balamanoramakara makes it very explicitly calling it as a prasthita miti avyaktam. That confused me. I said, okay, I looked at the dictionary meaning, it kind of made sense. That is why, I'm sure that is why he makes that point to say that it is avyaktam and not the usual meaning of prasthitam. So. But why it will depend on, look at the mantra and what is the context, why it does not mean prasthitam. Of course, we cannot probably eat, but... okay, if you get a chance, let us know. Thank you. I'll see. Okay. कर्तृकर्मणोः कृति षष्ठी इति अनुवर्तते. कृति नाम कृद्योगे कृदन्तेन योगे कर्तरि कर्मणि च षष्ठी स्यात्. सो कृदन्त यू नो इज ऑलवेज डिराइव्ड फ्रॉम धातु धातुभिः निष्पन्नाः कृदन्ताः कृत्प्रत्ययाः. सो कृत्प्रत्ययस् विल ऑलवेज हैव देयर ओन मीनिंग. कर्तरी भवितुम् अर्हति भावे कर्मणि. देयर्स अ वाइड रेंज ऑफ मीनिंग. सो इन एसोसिएशन विथ अ कृदन्त. सो इफ देयर इज अ कर्ता और अ कर्म इट विल बी इन षष्ठी विभक्ति. कृद्योगे कर्तरी कर्मणि च षष्ठी भवति. दिस इज नॉट अ विकल्प. ओके, कंपल्सरीली इट हैज टू बी षष्ठी विभक्ति. सो कारके कर्तृत्वे विवक्षिते तथैव कर्मत्वे विवक्षिते अपि षष्ठी भवति. कृष्णस्य कृतिः इति प्रथमं उदाहरणं. कृतिः नाम समथिंग, एन एक्ट ऑफ डूइंग समथिंग. यम कृष्णस्य कृतिः, दिस इज कृष्णस, जस्ट कृष्णस्य कृतिः, द एक्ट ऑफ डूइंग ऑफ कृष्ण. अत्र कृष्णः कर्ता. कृतिः इति भावार्थे क्तिन प्रत्ययः. स्त्रियां क्तिन इति क्तिन प्रत्ययः. भावार्थे इट जस्ट इंडिकेट्स एक्शन. भावार्थे यत्र प्रत्ययः तत्र क्रिया एव उच्यते. कृष्णस्य क्रिया इत्यर्थः. क्रिया, when if we say it by different words, they are all
समानार्थक दे आर ऑल कृदंता कृति इत्यपि क्रिया इत्यपि सो कृष्णस्य कृति कृष्णः कर्ता जो कृष्णः करोति इत्यर्थे आई मीन इट इज नॉट समानार्थक यू कैन नॉट हैव एग्जैक्ट सिनोनिम्स बिटवीन कृदंता एंड दिस सो कृष्णस्य कृति कर्तुः षष्ठी भवति वी नेचुरली यूज दिस ओके वी डू नॉट से कृष्णेन कृति इट शुड एक्चुअली हैव बीन कृष्णेन कृति कृष्णेन क्रियते इति यथा भवति तथा कृष्णेन कृति इति भवेत् भावे यदि तिङ् प्रत्ययः क्रियते इति सो where karma is not vivakshita if you have the bhavarthe pratyaya then for karta we use tritiya karta karanaya tritiya itena tasya apavadatvena atra shashti vibhakti bhavati krishnasya kritihi natu krishnena kritihi krishnasya kritiriti bhave striyam ktin okay krishna kartruka srishtihi ityarthaha something which was done by krishna here if we refer to srishti krishnasya kritihi srishtihi so the srishti was created by krishna so krishna is the karta krishna kartruka srishtihi ityarthaha jagatah karta krishnah krishnah karta krishna is the creator kasya nama jagatah krishnah jagat karoti iti prayoha krishna creates the world now if you are using kridanta karta कर्ता इति तृच् प्रत्ययः तेनैव कर्ता अभिधीयते सो कर्ता इज अ तृच् प्रत्ययान्त इट मीन्स द वन हू डस ओके पक्ता कर्ता हर्ता भर्ता ऑल दीज आर तृच् प्रत्ययान्तस कर्तरी तृच् प्रत्ययः भवति सो द कर्ता हैज ऑलरेडी बीन इंडिकेटेड बाय द तृच् प्रत्यय दैट इज व्हाई फॉर द कर्तृवाचक दैट इज कृष्णा वी हैव प्रथम कर्तुः अभिहितत्वात् तृच् प्रत्ययेन कर्तुः अभिहितत्वात् कर्तुः प्रथमा विभक्तिर् भवति कर्म जगत् कर्मणः कर्मणि द्वितीया इत्यनेन द्वितीयायां प्राप्तायां तदपवादत्वेन कर्तकर्मणोः कृति इत्यनेन षष्ठी सो द कर्मवाचक विल हैव षष्ठी जगतः कर्ता न तु जगत् कर्ता इति तिङन्तस्य प्रयोगः कृष्णः जगत् करोति सो इट्स अ कर्तरि प्रयोग कृष्णः कर्ता करोति किं करोति जगत् करोति जगत् कर्म सो कर्मणः द्वितीया विभक्तिः भवेत् कृद्योगे कर्ता इति कृद्योगे कृष्णः जगतः कर्ता जगतः इति षष्ठी विभक्तिर् भवति जगतः कर्ता इति जगत् कर्मक सृष्टि अनुकूल व्यापारवान् इत्यर्थः सो दट सूत्र इज प्रिटी सिंपल इवन देयर इज अ लॉट ऑफ अख्यार्थ देयर इज नथिंग टू नो अबाउट द सूत्र बट द सूत्र कम्स विद अ लॉट ऑफ एक्सेप्शंस कुत्र भवति केषुचित् विषयेषु कृद्योगे षष्ठी निषिध्यते सो विदाउट नोइंग दैट वी कैनॉट अप्लाई दिस सूत्र दैट इज द प्रॉब्लम देयर आर अ फ्यू सूत्रस व्हिच स्टेट दैट इन पर्टिकुलर कृदंतास इन एसोसिएशन विद पर्टिकुलर काइंड्स ऑफ कृदंतास वी कैनॉट यूज दिस कृद्योग षष्ठी ओके सो वी टू अंडरस्टैंड द अपवादस फर्स्ट एंड देन अप्लाई कर्तकर्मणो कृति गुणकर्मणि वेष्यते इति वार्तिकम् अस्ति गुणकर्म इस आर टू काइंड्स ऑफ कर्म प्रधानम कर्म भवति तथैव गौणम कर्म भवति अकथितञ्च इति सूत्रेण अपादानादिषु कारकेषु अविवक्षितेषु कर्मत्वं भवति तत्र विकल्पेन षष्ठी विभक्तिर् भवति अप्रधान कर्मणि षष्ठी विकल्पेन भवति इत्यर्थः नेता अश्वस्य सृघ्नस्य सृघ्नं वा सो कर्ता अत्र नोक्तः द कर्ता हैज नॉट बीन टोल्ड अश्वस्य नेता ही टेक्स द हॉर्स अश्वः प्रधानम कर्म सो द मेन कर्म इज अश्व तस्य षष्ठी भक्तिर् भवति अश्वस्य नेता द वन हू टेक्स नेता नयति इति नेता द वन हू टेक्स इज कॉल्ड नेता सो तस्य तत्र कर्ता अत्र नोक्तः कर्ता हैज नॉट बीन स्पेसिफाइड हियर वी कैन टेक से कृष्णः कृष्णः अश्वस्य नेता कृष्णा टेक्स द हॉर्स अश्व प्रधान कर्मवाचकस्य अश्वस्य षष्ठी भवति कुत्र नयति अश्वं सृघ्नस्य नयति सृघ्नं नयति तत्र सृघ्नम् इति कर्म सृघ्न इज द कर्म सृघ्न इज द नेम ऑफ अ प्लेस अ पर्टिकुलर कंट्री इज सृघ्न सो ही टेक्स द हॉर्स ही लीड्स द हॉर्स इन द सृघ्न कंट्री ग्रामम अजाम नयति इफ यू रिमेंबर फ्रॉम अकथितञ्च ग्रामे अजाम नयति इति अधिकरणस्य विवक्षायाम् अकथितञ्च इत्यनेन कर्मत्वं भवति सो द सृघ्न इज द गौण कर्म ओके प्रधानं कर्म अश्वः गौणं कर्म
सो सुघ्नम अश्वस्य नेता, सुघ्नस्य अश्वस्य नेता विकल्पेन षष्ठी भवति। यदि अप्रधानकर्मणः अपि षष्ठी भवति तर्हि सुघ्नस्य अश्वस्य नेता इति प्रयोगः। यदि अप्रधानकर्मणः षष्ठी न भवति तर्हि सुघ्नम् अश्वस्य नेता, अश्वस्य सुघ्नम् नेता, अश्वम् सुघ्नम् नयति इत्यर्थे प्रधानकर्मणः नित्यम् षष्ठी विभक्तिर्भवति, अप्रधानकर्मणः विकल्पेन षष्ठी विभक्तिः भवति। नेता अश्वस्येति अकथितञ्च इत्यत्र ग्राममजां नयति इत्युदाहरणे अजा प्रधानं कर्म, ग्रामस्तु गुणकर्म इति प्रपञ्चितं प्राक्। तत्रैव कारकप्रकरणे अकथितञ्च इति सूत्रे उदाहरणविवरणे उक्तम् एतत् सर्वं। वि आलरेडी सीन् विच् इस् द प्रधानकर्म, विच् इस् द गौणकर्म। ग्रामस्तु गुणकर्म इति प्रपञ्चितं प्राक्। तद्रीत्या अत्र अश्वः प्रधानकर्म, सुघ्नस्तु गुणकर्म इति ज्ञेयम्। तेन गुणकर्मणः विकल्पेन भवति। कृति किम्? तद्धिते माभूत् कृतपूर्वी कटम् अस्ति। कर्तृकर्मणोः कृति इति किमर्थम् उच्यते इति प्रश्नः। कृत् शब्दग्रहणस्य किं प्रयोजनम् इति चेत् तद्धिते माभूत्। तद्धितान्तेन योगे कर्तृकर्मणोः षष्ठी न स्यात्, केवलं कृद्योगे एव भवति इति। दट् इस् द सेन्स्, बट् वाट् इस् द आशय आफ् द प्रश्न, प्रश्नस्य कः आशयः इति व्याख्याने दीयते। तद् व्याख्यान इस् एक्चुली वेरि लाङ्ग् हियर् अबौट् द कृतपूर्वी। वि विल् रीड् अ पार्ट् आफ् इट् टु अण्डर्स्टाण्ड् वाट् इट् मीन्स्। दर्स् फर्दर् आर्ग्युमेण्ट् विच् वि विल् नाट् गो इन् टु रैट् नौ। सो कृतपूर्वी कटम् कः अर्थः? कटः पूर्वं कृतः अनेन। सो ही बै हूम् अ कट हेस् बीन् मेड् अर्लियर्, कश्चित् कदा। सो ही हेज् मेड् अ कट अ मेट् अर्लियर् इत्यर्थे कृतपूर्वी कटम् इति प्रयोगः। देर् कृतपूर्वी रेफर्स् टु द पर्सन् हु डिड् इट्। सो वाट् डिड् हि डु? हि डिड् द कट। सो कटस्य कृतपूर्वी इति न भवति, कटं कृतपूर्वी। कट इस् द कर्म, ओके, कटः अनेन कृतः, ओके। सो कटः कर्म, कर्मणः षष्ठी न भवति तद्धितयोगे, यतोहि कृतपूर्वी इति तद्धितप्रत्ययान्तः। तेन योगे कर्मणः षष्ठी न भवति, द्वितीया एव भवति, अतः कटं कृतपूर्वी इति प्रयोगः दृश्यते। कोऽर्थः? कृतपूर्वी कटम् इति। सो बिफोर् दट् देर् इस् अवतरणिका वेर् हि एक्स्प्लेन्स् वै दिस् क्वश्चन् अरैसस्। ओके, आफ्टर् द नेता अश्वस्य एक्स्प्लेन्स् अश्वः प्रधानकर्म, सुघ्नस्तु गुणकर्म इति ज्ञेयं स्यादेतत्। कृति इति व्यर्थम्, सेस् द वर्ड् कृति इस् नाट् रिक्वैर्ड्। वै? न च तिङ्व्यावृत्त्यर्थं तत् इति वाच्यम्। यु के नाट् से दट् इट् इस् टु प्रिवेण्ट् षष्ठी इन् केस् आफ् तिङन्त। तिङन्तप्रयोगे अश्वं नयति इति अर्थे षष्ठी न भवेत् इति तिङ्व्यावृत्त्यर्थं कृत् ग्रहणम् इति वक्तुं न शक्यते। किमर्थं? न च तिङ्व्यावृत्त्यर्थं तत् इति वाच्यम्, ओदनं पचति इत्यादौ न लोकाव्ययनिष्ठा इति लादेशयोगे षष्ठी निषेधादेव षष्ठ्यभावसिद्धेः। देर् इस् अ सूत्र लेटर् एस् ए सेट् द कर्तृकर्मणो कृति कम्स् वित् निषेधस्। द प्रधान निषेध फार् दिस् इस् न लोकाव्ययनिष्ठा खलर्थतृणाम्। इस् इस् ल नाम लादेशाः, वेर् देर् इस् एन् आदेश फार् अ लकार देर् इस् नो कृद्योग षष्ठी। आल् तिङ् प्रत्ययस् यत्र यत्र तिङ् प्रत्ययः भवति सर्वत्र लादेशाः एव। देर् आल्वेस् अन् आदेश टु ए लकार, दट् इस् वै वि से अ लकार, रैट्? इफ् यु हव् नो बेसिक्स् आफ् तिङन्त प्रकरण, इनिशियलि देर् इस् लकार, ओके, भूधातोः वर्तमाने अर्थे उच्यते लट् लकारः क्रियते, सो ल, एण्ड् द लकार इस् रीप्लेस् देन् वै द तिङ् प्रत्ययस् इत्यनेन। सो एनिवेर् without a lakara you cannot have a ting pratyaya. Anywhere you go you first add the lakara and then the lakara is replaced by ting. So sarvatra ting pratyayaha ladeshaah, there are always ladeshas. So nalokavyaya ityanena shashtyaah nishedhah bhavati. Everywhere if it is tinganta we cannot have krityoga shashti because of the nishedha nalokavyaya. So in that case you don't need to mention kriti to prevent a tinganta, because of the nishedha itself it prevents shashti in tinganta. Kevalam kartu कर्मणोः इति उक्ते अलम् इति आक्षेपः। न च तिङ्गावृत्त्यर्थं तत् इति वाच्यम्,
ओदनं पचति इत्यादौ न लोकाव्यय इति लादेशयोगे षष्ठी निषेधादेव षष्ट्यभाव सिद्धेः. सो द अभाव ऑफ षष्ठी इज देयर. शतेन क्रीतः शत्योश्वः इत्यादौ तु तद्धित यत् प्रत्यय अभिहितत्वादेव अश्वादेः षष्ठी न भविष्यति. सो नौ यू से इट इज नॉट टू प्रिवेंट अ तिङन्त. इज इट टू प्रिवेंट अ तद्धित? नो. इफ यू टेक द जनरल केस ऑफ तद्धित, शतेन क्रीतः इत्यस्ति, शत्यः अश्वः, अश्वं शतेन क्रीणाति, ही बाइज अ हॉर्स विथ अ हंड्रेड. नौ व्हाट इज हैपनिंग हियर, शतेन क्रीतः इति कर्मार्थे एव यत् प्रत्ययः विहितः. सो वी सॉ दिस एज एन एग्जांपल टू द अभिहित. कर्मणः अभिहितत्वादेव तत्र तृतीया न भवति इति उक्तं, तथैव षष्ठी अपि न भवति, सिंस द कर्म हैज ऑलरेडी बीन इंडिकेटेड बाय द तद्धित प्रत्यय. सो वेर एवर यू गो इन द तद्धित प्रत्यय, द कर्ता और द कर्म will be indicated by the tadhita pratyaya itself. So in that case abhihitatvadeva shashti na bhavati, since it is already abhihita. Anabhihite kartari karmani va shashti anena vidhiyate, tatra sarvatra abhidhanam bhavati ityatah shashti tadvyavrutyartham krudyogena prayojanam nasti iti akshepah. नच तिङ्व्यावृत्त्यर्थं तत् इति वाच्यम्. ओदनं पचति इत्यादौ न लोक इति लादेशयोगे षष्ठी निषेधादेव षष्ठ्यभाव सिद्धेः. शतेन क्रीतः शत्योश्वः इत्यादौ तु तद्धित यत् प्रत्यय अभिहितत्वादेव अश्वादेः षष्ठी न भविष्यति. न च देवदत्तं हिरुक् इत्यादौ हिरुगादि अव्ययबोध्यवर्जनादिक्रियां प्रति कर्मत्वादनेन षष्ठी शङ्क्या न लोकाव्यय इति तन्निषेधात्. He says there are some cases where an avyaya indicates a kriya. So he is considering all cases where there is a kriya. Kriya is primarily indicated by a tinganta. So tinganta yoga shashti na loka ityanena nishidhyate. Kridanta yoga vidhiyate. Taddhita yoga tu taddhita pratyayena abhihitatva shashti na bhavati. Avyaya yoga varjanarthe devadattam hiruk. Devadattam varjayitva tyaktva ityarthe hirukkiti avyayam. देवदत्तं हिरुक् इत्यादौ हिरुगादि अव्ययबोध्य वर्जनादि क्रियां प्रति कर्मत्वात् अनेन षष्ठी शङ्क्या न शङ्क्या. सो इवन इन असोसिएशन विथ एन अव्यय यू कैन नॉट यूज कर्तकर्मणो कृति बिकॉज न लोकाव्यय न लु उक अव्यय. सो इन दट सूत्र षष्ठी निषेध सूत्र वी ऑल्सो हैव अव्ययस. अव्ययानां योगे षष्ठी न भवति इत्यपि उक्तम्. अतः तत्रापि तद् व्यावृत्त्यर्थमपि कृद्ग्रहणं नापेक्षते. ही इज जस्ट मेकिंग अ केस दैट कृति इज नॉट रिक्वायर्ड बिकॉज इन ऑल अदर केसेस वी नेचुरली कैन नॉट हैव षष्ठी. शेषत्व व्याख्यायां तु षष्ठी अत्र इष्यत एव. सो इन ऑल दोस केसेस वेदर इट इज तिङन्त तद्धित और दिस अव्यय शेषे षष्ठी भवत्येव. तिङन्त योगे कर्मणि षष्ठी न भवति न लोकाव्यय इति निषेध, न व्ययोगे अपि न भवति, तद्धित योगे अभिहितत्वात् न भवति. एवञ्च परिशेषात् कृद्योगे एव इयं षष्ठी पर्यवस्यति. परिशेषात् बै एलिमिनेशन यू हैव एलिमिनेटेड ऑल अदर पॉसिबल थिंग्स. सो इट बै दट एलिमिनेशन वी कैन डिसाइड दट इट इज ओनली इन कृद्योग दट दिस पर्टिक्युलर षष्ठी अप्लाइज. सो ही डज नॉट नीड टू स्पेसिफाई कृति इज वॉट इज द आर्ग्यूमेंट. सो फॉर दट दीक्षितर गिव्स द काउंटर एग्जाम्पल ऑफ कृतपूर्वी कटम. कृतपूर्वी कटम इज वन केस ऑफ तद्धित वेर द कर्म हैज नॉट बीन इंडिकेटेड बाय द तद्धित बिकॉज द तद्धित प्रत्यय देर इंडिकेट्स द कर्ता. इट्स अ वेरी स्पेशल प्रयोग. ओके, कृतपूर्वी इज नॉट एन ऑर्डिनरी प्रयोग. It's a very special kind. It's kritapurvi kattam iti. So kaha arthaha, we will just see now. Kataha purvam kritaha anena iti laukika vigrahaha. It means anena yena kartrina purvam kataha kritaha. Tatra purvam iti kriya visheshanam. So purva is a kriya visheshana. It qualifies the kriya, the action of doing. Purvam kataha kritaha. पूर्वं कृतः कृतपूर्व इति भवति. सुप्सुपा इति समासः. पूर्वं कृतः इत्युक्ते पूर्वं इति क्रियाविशेषणं, तस्य द्वितीयविभक्तौ भवति. सुप्सुपा इत्यनेन समासः. अनेन इति अनुवृत्तौ कृतपूर्वशब्दात्
पूर्वादिनि ही सपूर्वाच्च इति इनि प्रत्ययः तद्धितः सो द प्रत्यय देयर एडेड इज द इनि व्हिच इज अ तद्धित प्रत्यय इट इज इन कर्तरि ओके तत्र करोति क्रियापेक्षया कटस्य कर्मत्वात् अनेन षष्ठी प्राप्तौ तद्धितयोगात् न भवति सो किं कृतं कटः कृतः सो कट इज द कर्म फॉर द क्रिया विच इज इंडिकेटेड बाय द कृ धातु सो तेन कर्तकर्मणोः कृति इत्यत्र कृति इति अनुक्ते इफ ही डज नॉट से कृति अत्रापि कटशब्दान् षष्ठी विभक्ति स्यात् सो तद्व्यावृत्त्यर्थं कृति इति गृह्यते इति दीक्षितानां मतम् So then he goes on with an argument to justify if Kritapurvi is really possible or not. Okay, so we'll leave that as we'll probably understand it when you come to the Tadhita. It's a very, special kind of prayoga where find it. But Kritgrahana here is for to prevent the operation of this sutra in case of Tadhitas like Kritapurvi. So we'll stop here, and next tomorrow we'll see Ubhaya Prapto Karmani. What happens if there is both karta and karma? Okay. If you look at the example again, he says Krishnasya Kritihi. Okay. It is Bhave Pratyaya. He does not indicate this, and Jagataha Karta. He does not indicate the karta. Okay. So what happens when both karta and karma are present? Will both of them get Shashti or will only one? So that is from Ubhaya Prapto Karmani, which we'll see in the next class. Any questions? Soumya ji, I had a question was, when you say Kritapurvi Katam, here we are telling that Krita is a Kartari Prayoga. So, which means the Karta is Abhihita, right? So, Karta has been designated and not, we it is not Kartari Prayoga. So, is it Karmani Prayoga then? Sorry, wait. It's a bhave prayoga. That is what he goes on with the argument there. There is no karmatva vaksha. Krita, the kta pratyaya is always bhute karmani ktaha. So here it does not refer to the karta because the karta was not the one which did it. Okay, kataha kritaha. Right. So it is actually refers to the karma. Right. He says it is not karma na anabhihitam because he says the problem there is that kritapurvi, can you do a samasa there? There is a sapekshatva, kim kritam iti, there is no samarthya. So the argument which the Manamanamakama summarizes is that you cannot do a samasa there because krita is associated with the kata and not with the purva. Okay, its direct association is with the kata. So how do you do a samasa and then how do you say karma nabhita? So the thing he says is the process there is initially you just say kritaha, bhave, karmanaha, avivaksha. You don't indicate. There is no vivaksha of a karma. You just have purvam kritaha, done before. What is not intended. So therefore, there is no apeksha of something else. So you do a samasa. So the karma is also not abhita because at that stage, karma is not vivakshita. Okay? You just do a samasa, you say krita purva. On that, you add kartari tadhita. So one who, by whom it was krita purva. Anena krita purva. So it becomes krita purvi. Now, we bring in the karma. So when you bring in the karma now, karma is anabhita. Even though the pratyaya there is kta, it has not indicated the karma because of this. If it indicates karma, you cannot do a samasa there. So without, at the stage of doing the samasa, the karma is not in the picture. We just do samanye bhave kta pratyaha and then you add the what purva, you make the samasa, then you add the tadhita, and then when the karma comes in, karma anabhitam, ataha dvitiya athava shashti prapnoti. Kridgahana abhave shashti prapnoti, then nasti ityataha karmani dvitiya ityanena dvitiya bhavati. So that is the whole argument which is there, which I did not go into detail. But then we could have done the shesha shashti there, right? Then you don't need it. What? Still we could have done it with the Sheshe Shasti without Kriti. We can still, because Sheshe Shasti is not coming in this one. Sheshe Shasti might apply, but if you don't have Kriti, you cannot have Dvitiya at all. Katam Krita Purvi. Okay. You need Dvitiya. Shasti is always there. I mean, whenever you need Shasti, you can have Sheshe Shasti. Oh. But then, you cannot have Dvitiya there. So there is no Krit Grahana.
कृतज्ञ देना वाला यू भी नीड द्वितीया प्रयोग इज हर्ड सो यू नीड टू सब्सटेंशिएट द द्वितीया हाँ सो सो दिस इज व्हाट इज माय मंत्र नाउ सिद्धस्य गति चिंतनीय आई थिंक वन ऑफ द सिद्धस्य बुक्स गतिः चिंतनीय चिन्तनीयः सेज दैट डोंट ट्राई टू आर्ग्यू जस्ट ट्राई टू फाइंड अ रीजन टू प्रूव सिद्धस्य द गतिः चिंतनीयः इज द पर्पस ऑफ व्याकरण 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 शास्त्र इज नॉट टू से ओके दिस प्रयोग इज रॉन्ग इट इज टू हाउ इज दिस प्रयोग राइट एज लॉन्ग That's एज इट right. इज विशिष्ट प्रयोग Because दैट one of इज the argument he given in one of the book is that is it akarmaka asakarmaka kriya sakarmaka asakarmaka so he goes on and on and on the akarmak if it akarmak then you cannot do asas you cannot do in pratyaya and the krita purvi and he goes on so That is what I mean. Initially, we treat it as akarmaka, that is avivakshita karma, and then we bring in the karma. So right that is all because of that. Sthitasya gatihi, that is the, yes, you're right that it should be the mantra of vyakarana. It is not, it happens that when we try to go into the study of vyakarana, we feel frustrated. But we should keep in mind that that was the very purpose for which vyakarana shastra is there. शब्दानाम् अनुशासनम् शब्दाः प्रयुक्ताः तेषाम् अनुशासनम् इदम् न तु शब्दनिर्माणम् अथवा इट इज नॉट टू जज वेदर ओके दिस प्रयोग इज रॉन्ग इट इज वेरी इजी टू से ओके दिस इज रॉन्ग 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 बट हाउ टू से दैट इट इज राइट बिकॉज इफ व्याकरण कीप्स डूइंग दैट व्याकरण विल बी लॉस्ट द प्रयोग विल ऑलवेज बी देयर इट इज द व्याकरण विच विल बी लॉस्ट इफ इट सेज इफ इट कैन नॉट जस्टिफाई द प्रयोग सो द भाष्यकार मेक्स इट वेरी क्लियर मेनी टाइम्स प्रयोग शरणाः वैयाकरणाः देयर इज नो क्वेश्चन अबाउट व्याकरण हैज टू गो बिफोर प्रयोग बट व्हाट सॉर्ट ऑफ अ प्रयोग इज व्हाट इट मैटर्स लाइक वेयर दैट इज वेयर ही मेक्स अ डिफरेंस बिटवीन शिष्ट प्रयोग इट डज नॉट मीन आई डू सम प्रयोग एंड व्याकरण विल ट्राई टू जस्टिफाई इट सो आई थिंक सम टाइम बैक सडगोपनजी एंड मायसेल्फ एंड हेमदेव वी वेंट इनटू दैट दिस सूत्र एंड वी आर लुकिंग एट दैट व्हाट इज argument he gives an example of Bhattikavi and all maybe after all this is over maybe one before sometime before a class something you can tell us the why the Bhattikavi dade lokasya but he tries to justify this prayoga there and he was the Balamanorama gives an example of Bhattikavi there there may be some other occasion you can help us understand it's yeah sure we can do that Thank you so much. Yeah, it is pretty this because it's just one single prayoga which he is trying to justify there. So it happens. I mean, it's a bit complicated. We can do it sometime, no problem. Okay, I think we'll stop here for today. Yena Anshira Samamna, Amadhyamya Maheshwara, Antutsam Vyakaranam Proktam Tasmai Paninaye Namaha, Manitraya Namaskatya, Taduktish Paribhavya Cha, Vyakarana Siddhanta Kaumudiyam Virachate. We'll see tomorrow. Thank you.